श्रीमद्भागवतम् प्रथमस्कन्दः अथ सप्तदशोऽध्यायः। सूत उवाच, तत्र गोमिथुनं राजा हण्यमानामनाथवत् दण्डहस्तं च वृषलं ददृशे नृपलाञ्छनं वृषं मृणालधवलं मोहन्तमिव बिभ्यतं वेपमानं पदैकेन सीदन्तं शूद्रताडितम् गां च धर्म दुघादीनां वृषं शूद्रपदाहतां विवत्स्यां साश्रुवदनां क्षामां यवसमिच्छतिं प्रपच्छ रथमारूढः कार्तस्वरपरिच्छदं मेघगम्भीरया वाच समारोपितकार्मुकः कस्त्वमच्छरणे लोके बलाद्धंस बलान्वलि नरदेवोऽसि वेषेण नटवत्कर्मणा द्विजः यस्तं कृष्णे गते दूरं सह गांडीव धन्वना शोच्यस्य शोच्यान्हरः सीप्रहरन् वधर्मर्हसि त्वं वा मृणालधवलः पादैर्नूनः पदाचरन् वृषरूपेण किं कश्चित् देवो नः परिखेदयन् न जातु पौरवेन्द्राणां दुर्दण्डपरिरम्भिते भूतलेनुपतस्त्यस्मिन् विणाते प्राणिनां शुचः मासौरभेयानुसूचो वेत्युते वृषलाद्भयं मा रोदिस्व भद्रं ते खलानां मयि सस्तरि यस्य राष्ट्रे प्रजाः सर्वास्त्रस्यन्ते साध्वसाधुभिः तस्य मत्तस्य नास्यन्ति कीर्तिरायुर्भगो गतिः एष राज्ञां परो धर्मो हार्त्यानामार्तिनिग्रहः अतः एनं वधिष्यामि भूताद्रुहमसत्तमम् को वृश्चत्तव पादांस्त्रीन् सौरभेय चतुष्पद मा भुवांस्तादृशो राष्ट्रे राज्ञां कृष्णानुवर्तिनाम् आख्याहि वृषभद्रम्बः साधूनामाकृतागसाम् आत्मा वैरूप्यकर्तारं पार्थानां कीर्तिदूषणं जनेनाज्ञा सघं युञ्जन् सर्वतोष्य च मद्भयं साधूनां भद्रमेव स्या दसाधूदमने कृते अनागस्विह भूतेषु य आगस्क्रिन् निरङ्कुशः आहर्तास्मि भुजं साक्षा दमर्त्यस्यापि साङ्गदं राज्ञो हि परमो धर्मः स्वधर्मस्थानुपालनं सासोत्योऽन्यन्य यथा शास्त्र मनापद्युत्पथानिह धर्म उवाच एतद्वः पाण्डवेयाणां युक्ता मार्ता भयं वचः येषां गणगणैः कृष्णो दौत्यादौ भगवान् कृतः न वयं क्लेशबीजानि यतः शुः पुरुषर्षभः पुरुषं तं विजानीमो वाक्यभेदो विमोहितः केचिद् विकल्पवशना आहुरात्मानमात्मनः दैवमन्यो परे कर्म स्वभावमपरे प्रभुम् अप्रत्यर्काद्यनिर्देश्य दिति केष्वपि निश्चयः अत्रानुरूपं राजर्षे विमृश्य श्वमनीषया सूत उवाच एवं धर्मे प्रवदति स सम्राणी द्विजसत्तम समाहितेन मनसा विच्छेदः पर्यचष्टतं राजोवाच धर्मं ब्रवीषि धर्मज्ञ धर्मोऽसि वृषरूपधृक् यदा धर्मकृतः स्थानं शूचकस्यापि तद्भवेत् अथवा देवमायाया नूनं गतिरगोचरा चेतसो वचश्चापि भूतानामीति निश्चयः तपः शौचं दया सत्य मिति पादः कृते कृतः अधर्मांस्तैस्त्रयो भग्नः स्मयन् सङ्गमदैस्तव इदानीं धर्मपादस्ते सत्यां निर्वर्तयेद् यतः तं जिघृच्छत्य धर्मोय मन्त्रिते नैधितः कलिः इयं च भूर्भगवता नासीत्योरुभरा सती श्रीमद्भिस्तत्पदान्यासैः सर्वतः कृतकौतुका शोचत्य श्रुकला साध्वी दुर्भगे बोध्यताधुना अब्रह्मण्य नृपार्याजुः शूद्रा भुक्षन्ति मामिति इति धर्मं महीं चैव सान्त्वयित्या महारथः निसातमाददे खड्गं कलये धर्महेतवे तं जिघांसुमभिप्रेत्य विहाय नृपलाञ्छनां तत्पादमूलं शिरस्या समगाद्भयविह्वलः
पतितं पादयोर्वीरः कृपया दीनवत्सलः शरण्येनाबधिच्छ्रीलो यो आह चेदं हसन्निव। राजोवाच नते गुढाकेशयशोधराणां बद्धाञ्जलिर्वे भयमस्ति किञ्चित् न वर्तितव्यं भवता कथञ्चन क्षेत्रे मदीये त्वमधर्मबन्धुः त्वां वर्तमानं नरदेवदेहे स्वनुप्रवृत्तोऽयमधर्मपूगः लोभो नृतं चोर्यमनार्यमाङ्हो ज्येष्ठा च माया कलहश्च दम्भः न वर्तितव्यं तदधर्मबन्धो धर्मेण सत्येन च वर्तितव्यो ब्रह्मावर्ति यत्र यजन्ति यज्ञैर्यज्ञेश्वरं यज्ञवितान् विज्ञः यस्मिन् हरिभगवान् इज्यमानः इज्यार्मूर्ति यजतां संतनोति कामान् मोघान् स्थिरजङ्गमाना मन्तर्बहिर्वायुरिवेश आत्मा। सूत उवाच परीक्षिते ममादिष्टः सकलिर्जातवेपतुः तमुद्यतासि माहोदं दण्डपाणिनिबोध्यतं। कलिरुवाच यत्र क्वचन वत्स्यामि सार्वभौमौ तवाज्ञया लक्षये तत्र तत्रापि त्वामात्तेषु सरासनं तन्मे धर्मभृतां श्रेष्ठ स्थानं निर्देष्टुमर्हसि यत्रैव नियतो वत्स्य आतिष्ठंस्ते सनुशासनं। सूत उवाच अभ्यर्थिस्तस्तदा तस्मै स्थानानि कलये ददौ द्यूतं पानं स्त्रियः सूना यत्र धर्मश्चतुर्विधः पुनश्च याचमानाय जातरूपमदात् प्रभुः ततो नृतं मदं कामं रजो वैरं च पञ्चमम् अमुनि पञ्चस्थानानि ह्यधर्मप्रभवः कलिः औत्तरेयेण दत्तानि न्यवसत्तन्निदेशकृत् अथैतानि न सेवेत बभूषुः पुरुषः कचित् विशेषतो धर्मशीलो राजा लोकपतिर्गुरुः। वृषस्यनंस्त्रान् स्त्रीन् पादान् तपः शौच्यं दयामिति प्रतिसन्दध आश्वास्य महिं च समवर्धयत् स एष ईतर्ह्याधास्त आसनं पार्थिवोचितं पितामहेनोपान्यस्त्यं राज्ञारण्यं विविक्षता आस्ते धूना स राजर्षिः कौरवेन्द्र श्रियोल्यसन् गजाह्वये महाभागश्चक्रवर्ती बृहत्सवः इत्थं भूतानुभावोऽयमभिमन्य सुतो नृपः यस्य पालयता क्षौणीं यूयं सत्राय दीक्षितः। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे कलिनिग्रहो नाम सप्तदशोऽध्यायः।